सदासत्वरूपं चिदानन्दकन्दं जगत्सम्भवस्तानसंहारहेतुं स्वभक्ते च यामानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं सायिनादम् भवद्वां तविद्वं समाताण्डमीड्यं मनोवागतीतं मुनित्यानगम्यं जगद्वापकं निर्मलं निर्गुणत्वां नमामीश्वरं सद्गुरुं सायिनादं भवां जनानां। स्वपादाश्रितानां स्वभक्तिप्रियाणां समुद्धारणातं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं सायिनादं सदानीं ववृक्षस्य मूलादिवासात् सुधस्राविणं तिक्तमप्यप्रियन्तम् तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं सायिनादं सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवां नृणां गर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं सायि नादम् अनेका श्रुतातर्कलीलाविलासै क्षमाविष्कृतेशा अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं सा सायिनादम् सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमग् जनामोददं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं सायिनादं श्रीसायीशकृपाणि नुणां नृणां सर्वादसिद्धिप्रद युष्मत्पादरजः प्रभावमतुलं दातापिव सद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो श्रीमत्साई मम साईरूपधरराघवोत्तमं भक्तकामविबुदत्रुमं प्रभुं मायायोपहत चित्तसुत्तये चिन्तयाम्याहमहर्निशं मुद सरत्सुदां सुप्रतिमं प्रकाशं कृपातपत्रं तव सायिनाद त्वदीयपादाब्धसमाश्रितानां उपासनादैव तस्सायिनादा स्तवैर्मयोपासनिनास्तु तस्त्वं रमेन्मनो मे तव पादयुग्मे भृङ्गो यदाब्दे मकरन्दलुब्धः अनेकजन्मार्जितपापशङ्क्षयो भवेद्भवत्पादसरोजदर्शनात् क्षमस्व सर्वान् प्रसीदः साईंसद्गुरोदयानि दे श्रीसायिनाथचरणामृतपूर्णचित्ता तत्पादसेवनरताः सततं च भक्ता संसारजन्यदुरितौ ग कैवल्यदामपरमं समवाप्नुवन्ति स्तोत्रम्ये भक्ता, यो नरस्तन्मनः सदा सद्गुरो साईनाथस्य कृपापात्रं भवेद्ब्रुवम् करचरणकृतं वा कायजं जम्बा, वा श्रवणनयनजं वा माणसं वापराधं विहितमहितमं वा सर्वमेतत्क्षमस्वा जय जय करुणाब्दे श्रीप्रभो सायिनादः